ఓం శివాయ నమ మహేశ్వరాయ నమ శంభవే నమ వినాగినే నమ శశిశేఖరాయ నమ వామదేవాయ నమ వృషభాషాయ నమ కపర్తినే నమ లీలలోహితాయ నమ శంకరాయ నమ శూలపాణియే నమ ఖడ్వాంగినే నమ విష్ణువల్లభాయ నమ శివవిష్టాయ నమ అంబికనదాయ శ్రీకంఠాయ నమ భక్తవక్షలాయ నమ భవాయ నమ శర్వాయ నమ త్రిలోకకేశాయ నమ శ్రీకంఠాయ నమ शिवप्रियाय नमः मुक्राय नमः कपालिने नमः कामराय नमः मंदकासुरसदनादाय नमः गंगाधराय नमः लाडशासाय नमः कालकालाय नमः कृपानिधिये नमः भीमाय नमः परशुहस्ताय नमः मृगवाणिये नमः जडाधराय नमः कैलासवासिने नमः कवचिने नमः कठोराय नमः त्रिपुरन्दकाय नमः विषंगाय नमः विषवारुडाय नमः भस्मत्तुलित विग्रहाय नमः सामप्रियाय नमः स्वरमायाय नमः त्रिमूर्तिये नमः मनीश्वराय नमः सर्वज्ञाय नमः परमात्मने नमः सोमसूर्यग्निलोक्षणाय नमः अवशिये नमः यज्ञमायाय नमः सोमाय नमः पंचवक्रदाय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापतये नमः हिरण्यरस्ते नमः दुर्दुषाय नमः गिरीचाय नमः गिरीशाय नमः मनहाय नमः भुजंगभूषणाय नमः पकर्काय नमः गिरिधन्विने नमः गिरिप्रियाय नमः हृदिवाससे नमः पुरातनाय नमः भगवते नमः प्रमादिभाय नमः मृत्युंजय नमः